वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनीं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। वदामि संस्कृतं नित्यं पठामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। हरिः ओम श्री गुरुभ्यो नमः। धन्यवादः। नमस्ते महोदय। नमस्कारः महोदय। नमस्कारः। बहु सम्यक् कक्ष्यां चालितवान् भवान्, अहं दृष्टवती। सम्यक् आसीत्। अत्र एतत् आत्मनेपदी रूपाणि सम्यक् अवगतम् इति मन्ये। पुनरेकवारं करणीयं वा? महोदय। अस्तु। भाषते तस्य वाक्यानि रचयन्ति वा? प्रथमं गायत्री महोदये। I'll do after 10 minutes. There are a lot of background noise is there. अस्तु I'll do after 10 minutes. अस्तु अस्तु। कार्तिक महोदय एव। भाषते। अध्यापकः सम्यक् भाषते। अध्यापकः सम्यक् पाठं सम्यक् भाषते। अध्यापिकाः सम्यक् पाठं भाषन्ते। वयं उत्तमं भाषामहे। किं कर्तुमर्हसि? अग्रे प्रिया महोदये वा? भाषते एव। अन्यत् यत्किमपि श्लाघते अर्थं स्कोल्ड् इस् इट् कण्डेम्? श्लाघते इत्युक्ते प्रेसिङ्ग्। प्रेस्। ओके। अध्यापकः छात्रान् श्लाघते। अम्बा पुत्रौ श्लाघेते। Oh no, is it for the okay, that's right. वयं नास्ति तत्र प्रथमपुरुषः एव बहुवचनं। अध्यापकाः छात्रान् श्लाघन्ते। अध्यापकाः छात्रान् श्लाघन्ते। मध्यमपुरुषरूपं कः वदति? ऋता महोदये वा? प्रयत्नं करोमि महोदय।
त्वं बालकं श्लाघसे, युवां बालकौ श्लाघेषे, श्लाघेथे श्लाघेथे, यूयं बालकाः श्लाघध्वे, बालकान् श्लाघध्वे। सुंदरी महोदये। त्वं संस्कृतं सम्यक् भाषसे, युवां त्वम् इत्युक्ते भाषसे युवां संस्कृतं सम्यक् भाषते, यूयं संस्कृतं सम्यक् भाषद्वे। अग्रे। हीना महोदये अस्ति किल? हीना महोदये। उत्तम पुरुष। मैडम उत्तम पुरुष। अहम संस्कृतं भाषे। आवां संस्कृतं भाषावहे, वयं संस्कृतं भाषामहे। अग्रे। निर्मल महोदय। What is the meaning of jayate? Jayate is born. जन्म होना। Oh, okay. Born. Okay. रामः जायते, रामः लक्ष्मणो जायते, रामः लक्ष्मणः भरताः जायन्ते। राम लक्ष्मण भरत शत्रुघ्नौ जायन्ते। अग्रे रमेश महोदय वा? अहम बालकं श्लाघे, आवां बालकौ श्लाघामहे, वयं बालकान् श्लाघामहे। बालकान् श्लाघामहे। अग्रे गच्छामः वा? कृ धातु तत्र गायत्री महोदये इतोपि नास्ति। अस्तु वदतु। गोपालः गृहकार्यं कुरुते, बालकौ गृहकार्यं कुर्वते, बालकाः गृहकार्यं कुर्वन्ते। कुर्वते कुरुते कार्तिक महोदय। मध्यम पुरुष also can I say? If you want to say, you can say. तं कार्यं सम्यक् कुरुते, युवां जागृत्या गृहकार्यं कुर्वते, यूयं जागृत्या कार्यं कुरुध्वे। अहं गृहकार्यं कुर्वे, आवां गृहकार्यं कुर्वहे।
वयं गृहकार्यं कुर्महे कुर्वे कुर्वहे कुर्महे कुर्महे कुरुते कुर्वाते कुर्वते कुर्वते पुरुषे कुर्वाथे कुरुध्वे अग्रे कार्तिक महोदय यूयम् अस्तु भिक्षुकाय धनं दद्वे यूयं यूयम् वयं भिक्षुकाय धनं दद्महे सम्यक् प्रिया महोदय महोदय I am going on mute for a while. अस्तु महोदय चिन्ता नास्ति प्रिया महोदय अहं दीपावली दिने किमपि मधुरः न पचे न पचे वा किमर्थम् what do I say? Bought it from the restaurant. How do I say that, Mahoday? Aham kreenami. Kim? Aham kreenami. Aham न क्रीतवती वा क्रीतवती वा Aham how do I say that I bought it from the shop? शृणोति वा? आपणतः अहं क्रीणामि क्रीतवान् क्रीतवती अहम् आपणतः क्रीतवती अतः किमपि न पचे सम्यक् ऋता महोदय You're on mute. What is the meaning of trayate? त्रायते रक्षा करना रक्षा करना नृपः जनान् त्रायते सैनिकौ जनान् त्रायेते सैनिकाः जनान् त्रायन्ते अग्रे Shall I continue? त्वं पाकशालायां किं पचसे? युवां पाकशालायां पायसं पचेथे यूयं ह्यः किं पचद्वे? अग्रे सुंदरी महोदय अहं भोजनं सम्यक् कुरुते अहं भोजनं सम्यक् कुर्वे आवां भोजनं सम्यक् कुर्वहे वयं भोजनं सम्यक् कुर्महे अन्यत् किमपि Mahoday, what is the meaning for trayate? त्रायते रक्षणा Okay. श्रीकृष्णः अस्मान् त्रायते इत्युक्ते किम्? Shall I try?
देवाः अस्माक will protect us. अस्मान् अस्मान् त्रायते. देवाः अस्मान् त्रायन्ते. Okay. त्वं बालकं त्रायसे. त्वं युवां महिले त्रायेते. युवकाः बालकं त्रायद्वे. युवकः यूयं बालकाः त्रायद्वे. हेना महोदये रामः ऋषीन् राक्षसान् त्रायते. राक्षसात् त्रायते. रामलक्ष्मणौ ऋषीन् राक्षसान् त्रायते. त्रायते. And Hanuman Sena, no. Vanar Sena Rushin Rakshasat Trayante. Sena Trayate. Sena Trayate. It will come single. Yeah. Ekvachan. अहम मध्यम पुरुष आरक्षकः बालकान् चोरात् त्रायसे. न आरक्षकः इत्युक्ते प्रथमपुरुषः एव. प्रथमपुरुषः sorry यूयं बालकान् चोरात् त्रायसे. त्वं त्रायसे. त्वं त्रायसे. युवां बालकान् चोरात् त्रायते. यूयं बालकान् चोरात् त्रायद्वे. निर्मल महोदय जननी रोटिकां पचते. जनन्यः रोटिकां पचन्ते. द्विवचन जनन्यो रोटिकां पचेते. Then उत्तम पुरुष अहम गृह कार्यं कुर्वे. आवाम गृह कार्यं कुर्वहे. वयम गृह कार्यं कुर्महे. रमेश महोदय अहम बालकं पुस्तकं ददे. आवाम बालकौ पुस्तकं दद्महे. वयं बालकाः पुस्तकान् दद्महे. वयं बालकान् पुस्तकान् दद्महे. पुस्तकान् नास्ति, पुस्तकानि. पुस्तकं पुस्तके पुस्तकानि. पुस्तकानि दद्महे. अग्रे गच्छामः वा? गायत्री महोदय अत्र लृट् लकार रूपाणि. लृट् लकारः इत्युक्ते भविष्यत्कालः.
Okay. Kartik Mahodaya, सम्यक् पाठं भाषिष्यते. अध्यापकौ पाठं भाषिष्यते. शिक्षकाः विद्यालये भाषिष्यन्ते. युवा त्वं with whom, to whom, how can I ask? केन. त्वं केन भाषिष्यसे? केन सह भाषिष्यसे. केन सह भाषिष्यसे? युवां केभ्यां सह भाषिष्येते? यूयं केभ्यः सह भाषिष्यद्वे? अहम् अध्यापिका सह भाषिष्ये. अध्यापिकया सह. ओके, अध्यापिकया सह भाषिष्ये. आवां मित्रे सह भाषिष्यावहे. वयं मित्रेण सह भाषिष्यावहे. आवां मित्रान् सह भाषिष्यामहे. मित्रान् वा? मित्रं मित्रे मित्राणि. Here it will be Tritiya, no? Mitrabhi. मित्राभिः सह भाषिष्यामहे. मित्रेण मित्राभ्यां मित्रेभ्यः वा? मित्रेभ्यः. वयं मित्रेभिः सह भाषिष्यामहे. अग्रे प्रिया महोदय. महोदय, मन्स्यन्ते इत्युक्ते किम्? मन्यते इत्युक्ते किम्? मन्यते मननं कोऽपि वक्तुं शक्यते वा? मन्यते इत्युक्ते किम्? We believe. महोदय न श्रूयते. We believe. We believe, Mother. We believe. We believe. We suppose. He is telling we believe. Believing. Manyate. अस्तु. मन्यते. वदतु. अहं गुरुं मंस्ये. गुरुवाक्ये मंस्ये. आवां मित्रौ मंस्यावहे. मित्रं मित्रे. मित्रं मित्रे मित्राणि इति रूपम्. आवां मित्रे मंस्यावहे. वयं मित्राणि मंस्यामहे. ऋता महोदय. शिक्षकः छात्रं श्लाघिष्यते. शिक्षकौ छात्रौ श्लाघिष्येते. शिक्षकाः
छात्रान् श्लाघिष्यन्ते त्वम् अनुजं श्लाघिष्यसे युवाम् अनुजौ श्लाघिष्येथे यूयम् अनुजान् श्लाघिष्यध्वे अहं मम शिक्षकाः श्लाघिष्ये आवां सर्वे छात्राः सर्वे छात्रान् श्लाघिष्यावहे वयं बालकान् श्लाघिष्यामहे। तत्र सर्वे छात्रान् इति न छात्रान् इत्यस्ति किल, अतः सर्वान् छात्रान्। सर्वान् छात्रान्। धन्यवादः महोदय। सुन्दरी महोदय। बालकः मातृभाषां सम्यक् भाषिष्यते। बालकौ मातृभाषां सम्यक् भाषिष्येते। बालकाः मातृभाषां सम्यक् भाषिष्यन्ते। त्वं मातृभाषां भाषिष्यसे। युवां मातृभाषां सम्यक् भाषिष्येते। यूयं मातृभाषां सम्यक् भाषिष्यते। अहं मातृभाषां सम्यक् भाषिष्ये। आवां मातृभाषां सम्यक् भाषिष्यावहे वयं मातृभाषां सम्यक् भाषिष्यावहे महे। हीना महोदय। अहं विदुषः व्याख्यान मनसि वयं विदुषोः व्याख्यान मनस्या वहे। एकनिमिषं। विदुषः इत्युक्ते विद्वान् and vidushoho means when his lecture. Vidushoho व्याख्यान मनस्या वहे। विदुषोः। विदुषः। It should be Vidusasya, right? No, I am talking about the Vidwan. Vidwan ka vibhakti. That is Shashti will come, I think. The Shashti is that Vidushaha, Vidushoho. Oh. Vidushaha, Vidushoho. Vidushoho. And Vayam Vidusham Vyakhyan Mansya Mahe. Mansya Mahe. Agree. निर्मल महोदय अग्रे गच्छामः। विदुषः is different. विदुषः विद्वान् विभक्ति in which विद्वान् तत्र रूपाणि वदतु महोदय। विद्वान् विद्वांसौ विद्वांसः। विद्वान् विद्वांसौ विद्वांसः। And the Shashti Vibhakti will be Vidushaha, Vidushoho, Vidusham. निर्मल महोदय।
अहम मित्रम उपहारम दास्ये। अहम आवाम मित्रम उपहारम दास्यावहे। वयम मित्रम उपहारम दास्यामहे। Then I'll try Pratham Purusha try dhatu. Sri Nripah Janan Trashyate. Nripah Janan Trasyate. Nripo Janan Trasyate. Nripah Janan Trasyante. अस्तु। What does it mean, Mahoday? त्रायते इत्यस्ति किल, तस्य लृट् भविष्यत्काल रूपाणि। लृट् लकारः त्रास्यते। महोदय, निर्मल महोदय, एकवारं अगेन वदतु, that last one, last sentence. नृपः जनान् त्रास्यन्ते। नृपाः जनान् त्रास्यन्ते। नृपः जनान् त्रास्यते, नृपौ जनान् त्रास्येते, नृपाः जनान् त्रास्यन्ते। अग्रे रमेश महोदय। कर्मकारः कार्यं करिष्यते। कर्मकारो कार्यं करिष्यते। कर्मकाराः कार्यं करिष्यन्ते। तत्र कर्मकारः इत्यस्ति वा, कर्मकरः अस्ति वा? कर्मकरः। कर्मकरः। पुनरेकवारं वदतु। कर्मकरः कार्यं करिष्यते। कर्मकरौ कार्यं करिष्यते। कर्मकराः कार्यं करिष्यन्ते। त्वं कार्यं करिष्यसे। युवां कार्यं करिष्यते। यूयं कार्यं करिष्यद्वे। अहं कार्यं करिष्ये। आवां कार्यं करिष्यावहे। वयं कार्यं करिष्यामहे। सम्यक्। अग्रे गच्छामः वा? इदानीम् आत्मनेपदी लोट् लकारः। छात्रः लोट् लकारः परस्मैपद्यां कथं भवति, एकवारं वक्तुं शक्यते वा? आं महोदय। पठतु पठतां पठन्तु। पठ पठतं पठत। पठानि पठाव पठाम। तत्तु परस्मैपदी रूपमस्ति। इदानीम् आत्मनेपद्यां कथं भवति? छात्रः गुरुं वन्दताम्। The student must salute the teacher. Let the student salute the teacher. छात्रौ गुरुं वन्देताम्। वन्दताम् वन्देताम्। तदनन्तरं छात्राः गुरुं वन्दन्ताम्। वन्दताम् वन्देताम् वन्दन्ताम्। अग्रे गच्छामः वा? भाष धातुः अस्ति चेत् भाषताम् भाषेताम् भाषन्ताम्। वाक्यानि रचयामः वा? गायत्री महोदय। बालकौ शिक्षकेन भाषताम्। बालकौ
शिक्षकेन सह भाषेताम् बालकाः शिक्षकेन सह भाषन्ताम् अग्रे प्रिया महोदये Mahoday, I'll be back in. एवं वा ऋता महोदय प्रथम पुरुष भक्तः देवं वन्दताम् भक्तौ देवौ वन्देताम् भक्ताः देवान् वन्दन्ताम् अग्रे सुंदरी महोदये अहं नास्ति अत्र प्रथमपुरुषरूपाणि एव जनकः प्रतिदिने भोजनं पचताम् जनकौ प्रतिदिने भोजनं पचेताम् जनकाः प्रतिदिने भोजनं पचन्ताम् हीना महोदये वृक्षाः शीतलवायुना कंपताम् वृक्षाः वृक्षौ शीतलवायुना कंपताम् वृक्षाः शीतलवायुना शीतलवायुना इति नास्ति शीतलवायुना कंपताम् अग्रे निर्मल महोदय भक्तः श्रीकृष्णात् वरं याचताम् भक्तौ श्रीकृष्णात् वरं याचेताम् भक्ताः श्रीकृष्णात् वरं याचन्ताम् रमेश महोदय बालकः वृक्षं वीक्षताम् बालकौ वृक्षः वीक्षेताम् बालकाः वृक्षः ईक्षन्ताम् इदानीम् अग्रे विशेषरूपाणि एतदपि आत्मनेपद्याः रूपाणि एव कृ धातोः गायत्री महोदये Shall I say for Dattam? वदतु Okay. Janani bhikshukaya annam dattam. Janani bhikshukayah भिक्षुकाभ्याम अन्नम ददाताम जनन्यो right जनन्यो जननी भिक्षुकाय अन्नम दत्ता जनन्यो भिक्षुकेभ्यः अन्नम ददाता जनन्यः भिक्षुकानां अन्नम ददाताम्
ददताम भिक्षुकाय ददताम। भिक्षुकाभ्याम भिक्षु हाँ भिक्षुका भिक्षुकान् भिक्षुके भिक्षुकाणां भिक्षुकेभ्यः वा भिक्षुकेभ्यः भिक्षुकेभ्यः अन्नं भिक्षुकेभ्यः ददताम् अन्नं ददताम्. Okay, I'm confusing between Sashti Vibhakti and this. हाँ In fact, in all three we can use just Bhikshukaya also. हाँ It doesn't have to be many. Yeah. But Yes, yes, तदपि yes. साधु हाँ The first, the karma only should be in yes, yes. Correct. Bahusha, Ekavachanam The Bahuvachanam. karta only should be there. Yeah. अग्रे Yeah, karta, ललिता sorry, karta महोदय only. वा महोदय प्रथम पुरुष सः छात्रः अभ्यासं सम्यक् कुरुताम् छात्रौ अभ्यासं सम्यक् कुर्वताम् छात्राः अभ्यासं सम्यक् कुर्वताम् इदानीं अधीते तस्य रूपम् अत्र न दत्तम् अतः अग्रे पश्यामः इदानीं मध्यमपुरुषः What is the meaning of adhite? अध्ययनं करोति Oh, okay. तस्य रूपाणि भवन्ति अधीते अधीयाते अधीयते इति अत्र न दत्तम् अतः अग्रे अग्रिमकक्ष्यायां पश्यामः एवमेव अस् धातुः उपविशति तस्य आस्ते आसाते आसते एव तद् लट् लकारः तस्य लोट् लकारः भवति आस्ताम् आसेताम् आसताम् एव तद् अग्रे पश्यामः इदानीं मध्यमपुरुषस्य आत्मनेपद्यां लोट् लकारस्य मध्यमपुरुषः त्वं गुरुं वन्दस्व एकनिमिषं तत्र परस्मैपद्यां लोट् लकारस्य रूपाणि मध्यमपुरुषे एकवारं वदन्तु वन्दसे वन्दिष्यते न it will be वन्दिष्यते न वन्देते वन्दद्वे वन्दसे वन्दते वन्देते वन्दते वन्देते वन्दन्ते तदनन्तरं मध्यमपुरुषः वन्दसे वन्देते वन्दद्वे वन्दद्वे अत्र आत्मनेपद्यां वन्दस्व वन्देथां वन्दध्वं त्वं गुरुं वन्दस्व युवां गुरुं वन्देथां यूयं गुरुं वन्दध्वम् अवगतम् अग्रे इदानीं कः वदति रमेश सुन्दरी महोदय वदतु पुत्रः जन्मदिने देवं वन्दस्व तत्र मध्यमपुरुषः किल पुत्रः कथम् आगच्छति तत्र त्वम् एव आगच्छति किल जन्मदिने देवं वन्दस्व युवां जन्मदिने देवं वन्देतां यूयं जन्मदिने देवं वन्दध्वं हीना महोदय
त्वं मधुराणि पचस्व युवां मधुराणि पचेतां यूयं मधुराणि पचध्वं निर्मल महोदय। त्वं सम्यक् संस्कृतं भाषस्व युवां सम्यक् संस्कृतं भाषेतां यूयं सम्यक् संस्कृतं भाषध्वम्। अग्रे रमेश महोदय। त्वं चलनचित्रं वीक्षस्व युवां चलनचित्रं वीक्षेतां यूयं चलनचित्रं ईक्षध्वम्। अग्रे गच्छामः वा? गायत्री महोदय। आत्मनेपद्यां लोट् लकारस्य मध्यमपुरुषस्य कृ धातोः विशेषरूपाणि। त्वं कस्मै पुस्तकं दत्स्व महोदय। सम्यक्। त्वं कस्मै पुस्तकं दत्स्व युवां काभ्यां पुस्तकं ददातां यूयं काभ्यः पुस्तकानि दद्ध्वम्। अग्रे ऋता महोदय। त्वं भिक्षुकं किं दत्स्व युवां भिक्षुकं अन्नं ददातां यूयं मम कृते पायसं दद्ध्वम्। इदानीम् आत्मनेपद्याः लोट् लकारस्य उत्तमपुरुषः। तत्पूर्वं परस्मैपद्यां लोट् लकारस्य उत्तमपुरुषस्य रूपाणि वदन्तु। वन्दे वन्दावहे वन्दामहे। वन्दे वन्दावहे वन्दामहे। आत्मनेपद्याम् अहं गुरुं वन्दै आवां गुरुं वन्दावहै वयं गुरुं वन्दामहै। वन्दै वन्दावहै वन्दामहै। अग्रे अहं संस्कृतं सम्यक् भाषै आवां संस्कृतं सम्यक् भाषावहै वयं संस्कृतं सम्यक् भाषामहै। अग्रे हीना महोदय। अहं पाकशालायां भोजनं पचै आवां पाकशालायां भोजनं पचावहै वयं पाकशालायां भोजनं पचामहे महे। निर्मल महोदय। अहं श्रीकृष्णात् वरं याचे आवां
श्री कृष्णात् वरम याचामहे वयम श्री कृष्णात् वरम याचामहे। रमेश महोदय। अहं चलनचित्रं वीक्षै आवां चलनचित्रं वीक्षावहै वयं चलनचित्रं वीक्षामहे। वीक्षामहे। हाँ, कृ धातुः। गायत्री महोदय। अहं गृहकार्यं न करवै आवां गृहकार्यं न करवावहै वयं गृहकार्यं सम्यक् करवामहै। अत्र तत् सहना भवतु अस्ति किल, सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै। सर्वे जानन्ति किल? हाँ महोदय। तत्र करवावहै इति किमर्थम् आगतं तत्र? तस्य अर्थः कः? सहना भवतु सहनौ भुनक्तु। It is द्विवचनं you and the student. तत्र टीचर एंड स्टूडेंट। अतः सह सहनौ अवतु। एक्चुअली इट इज सहना भवतु इति संधिः। तत्र संध्याः विच्छेदनं कुर्मः चेत् सह नौ अवतु सह नौ भुनक्तु सह वीर्यं करवावहै तेजस्वी नौ अधीतम् अस्तु मा विद्विषावहै विद्विषावहै। ओम शांति शांति शांतिः इति। महोदय भुनक्तु कः? अत्र the usually what happens once we learn a little, we become a little arrogant. It is human tendency. So the teacher, in ancient India, the teachers, they used to feel that they are yet to learn so many things. So they would, when a student comes to them, so they would say, let us learn together, let us walk together, let us work together. Like that. So this learning, let this learning give us more enlightenment. Ma vidvishavahai ityukte, let it not bring any ill feelings, dvesha. It should not lead to any what do you call this hatred, ill will. Hatred should not. Usually many times it happens, no? If the student excels the teacher, the teacher may become jealous of the student. So here they are saying, let this be for this learning be for our enlightenment and not for our ill feeling towards each other. Towards each other. And it also may happen that the student, once he excels the teacher, he also can become arrogant, isn't it? Yes. So that's why this is prayer by both the teacher and the student. It's an excellent prayer, and it is always good to not simply reciting the prayer,
But we must analyze how the rishis have come up with such great ideas. अतः तत्र सः वीर्यं करवावहै. Tejasvinau. Let us become enlightened. अस्तु. सुन्दरम्. अग्रे गच्छामः वा? This one is over. Da dadai. Tejasvino bhavavaha iti artha. Let both of us get enlightened. Yes. It is not saying you become enlightened, I will give you something. Yes. Nothing. I don't need that enlightenment, not like that. So it is for both of us. So in the Indian tradition, teacher is considered to be a catalyst. Yes. Not someone who is going to do everything for you. You are the one who is doing everything. The student does everything. Yes. The teacher is there as the person who will catalyze the process towards your journey. Teacher is only to help you to cross over. So, and that's why the respect is mutual. That's where this one. Agre. Da dhatuhu tasya. कः वदति? सुंदरी महोदय वा? अहं बालक. This is Uttama Purusha. Okay. Aham pratidine annam dadai. Avam pratidine bhojanam dadavahe. Vahai. Vayam pratidine annam dadamahai. Idani. If I say aham pratidinam, if I bring some karma here, pratidinam bhikshukaya, then I have to, because da dhatu is being used, I should say bhikshukaya. Chaturthi will come. Bhikshukaya annam dadai. Annam dadai. Dadai. Bhikshukaya. If receiver is there, then it becomes Chaturthi. If receiver is not there, then Ditiya will come. Yes. Bhikshukam annam dadai. Bhikshukam annam dadai, not correct. Bhikshukaya annam dadai. Bhikshukaya annam. Why do you need Tritiya there? You don't need it, no? No. If Bhikshukaya is not there, aham annam. Aham annam dadai. It can be for anybody. I am not specifying. When you specify, then it should be Chaturthi. Great. कः वदति? हिना महोदय वा? शिक्षकः पाठं भाषे. अध्यापकः पाठं भाषताम्. See? Already forgotten. We come to Uttama Purusha, we forget Prathama Purusha. Nirmal Mahodaya. I forgot. Tvam Jananeem Vandatham. Vandasva. It's very tricky. See? Yeah, it should be Jananeem, right? Jananeem. Yeah.
Tankan dosa. Tatra I think Tankana dosha. Tasya dvivachana roopam vadatu mahoday. Forgot now. Forgot. Vande tham. It will be Vande tham. No. Vandasva Vande. Vandasvai. And Vandadvam. Vandadvam. Vandasva Vandetham Vandadvam. Vandadvam Bahuvachan. Vandadvam. Bahuvachan is Vandadvam. Yeah. Astu. Agre gachamah. एतत्तु अत्रैव आगतः. Enemy must shiver. Shatruhu kampatam. Agre. Ramesh Mahodaya. Aham annam pachatam. Aham pachatam va? Pachai. Tandulam will come. Annam. Annam. Aham annam pachai. Aham annam pachai. Tasya dvivachana roopam kim bhavati? Pachavahai. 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 Bahuvachana roopam? Pachamahai. Pachamahai. This one is the easiest. Tatra yadi parasmaipadi asti tada katham bhavati? Vashantam. No, pachamaha. Pachami. Pachani. Lotlakarasya roopam vaktavyam. Pachantam. Pachantam. No, pachani. Pachani. See, यदि लोट्लकारः तस्य प्रथमपुरुषः किं भवति परस्मैपद्यां? पचतु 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 पचताम पचन्तु Pachantu. पचताम पचन्तु पचतु पचताम पचन्तु पच पचतम पचत पच पचतम पचत पचानि पचाव पचाम. अत्र आत्मनेपदी रूपम् अस्ति. अतः तत्र कथं भवति? पचतां पचेतां पचन्तां Pachantam. पचस्व पचतां पचद्वं पचै पचै पचावहै पचामहै पचै पचावहै Pachatve. Pachadve. Pachamahe. Uttam Purusha is very nice. Okay. Agre kah vadati? Mahodaya. Haraprasad Mahodaya. For rice, is it not tandulam instead of annam? Annam pachai. I cook rice. It's okay. Annam api sadhu prayoga hai. Okay. Okay. Agre kah vadati? Shall I tell? Dhanikah dhanam dadatam. Dhanikah dhanam dadatam. Dattam. Tatra dadatam iti nasti dattam. The boy watched the movie Balakaha Chalanachitram Drishya Swashya
ईक्ष इक्षतु आत्मनेपदी रूपम् आत्मनेपदी इक्षताम् ईक्षताम् आलोकताम् अग्रे कार्तिक महोदय वा आं महोदय अस्तु करिष्यामि आवां गृहकार्यं कुर्वावः अस्तु कुर्वावः गृहकार्यं कुर्वावहे कुर्वहे वा करवावहे कुर्वावहे आवां कुर्वावहे just now we discussed no करवावहे this sahanau avatu karavavahai same here also avam grihakaryam karavavahai. Whenever you have doubt, you immediately recollect how it comes in sahanau avatu tatra karavavahai. Avam grihakaryam karavavahai. Okay. Mahodaya, is it Chalana Chitram or Chala Chitram? Both are correct? Both are correct. Okay. Dhanyawada. Idanim subhashitani ayam nijaha. प्रिया महोदये पठति वा? आं महोदय। अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्. This is mine, that's another's. Such comparison is of the narrow-minded. Laghu chetasam. Generous types, but think whole world is my family. Ayam nijah. Kopi tasya vivaranam datum prayatnam karoti va? Samskrita bhashayam. Ayam निजः एषः मम बन्धुः एषः मम बालकः एषः मम मित्रम् एतत् चिन्तनं तदनन्तरम् अयं परः एषः मम बन्धुः नास्ति एषः मम पुत्रः नास्ति एषः अन्यः कोऽपि अस्ति एतादृशं चिन्तनम् अयं निजः परः वा अयं निजः वा परः वा इति गणना लघुचेतसाम् अल्पमनस्काः जनाः तादृशं चिन्तयन्ति किन्तु उदारचरितानां ये जनाः उदारचरिताः सर्वेषां कृते बहु प्रीत्या चिन्तयन्ति तेषां कृते वसुधा एव कुटुम्बकम्. Entire world is my family. Evam udaracharitaah chintayanti. Avagatam? Nijaha means mine?
Oh, never come across that word. Mine is also one meaning. Tatra Nijaha ityukte only mine is not the one. I am Nijaha. He is my relative, or he is very close to me. Like that. I see. Okay. Avagatam? Agre gachamah va? Idanim ऋकारन्त शब्दाः अत्र महोदय अहम उदारचित्तः गृहकार्यं एवं वा गृहकार्यं दृष्ट्वा मम नास्तु चिन्तयामि मम नास्ति इति न सर्वं मम कार्यम् इति चिन्तयतु सर्वेषां कार्यमपि भवान् एव करोतु एवं किमभवत् महोदय वेल्लनी न ताडितवती वा अस्तु इदानीं ऋकारान्त पुल्लिङ्गशब्दः कर्तृशब्दः तस्य वाक्ये कथं भवति इति प्रयत्नं कुर्मः वा सप्तमी विभक्ति पर्यन्तं करणीयम् महोदय ऋकारान्त वयं न दृष्टवन्तः उकारान्त उकारान्त एव दृष्टवन्तः ऋकारान्त पूर्णतः एकवारं एवं वा अस्तु एकवारं तस्य रूपाणि वदामः अभ्यासं कुर्मः तदनन्तरं वाक्यानि करणीयानि In fact, we have not done this at all. अतः एव अद्य कुर्मः किल तस्य प्रथमा विभक्त्यां कर्ता कर्तारौ कर्तारः पुनरेकवारं वदामः वा कर्ता कर्तारौ कर्तारः हे कर्तः हे कर्तारौ हे कर्तारः हे कर्तः हे कर्तारौ हे कर्तारः अग्रे गच्छामः वा द्वितीया विभक्त्यां कर्तारं कर्तारौ कर्तॄन् कर्तारं कर्तारौ कर्तॄन् तृतीया विभक्तिः कर्त्रा कर्तृभ्यां कर्तृभिः कर्त्रा कर्तृभ्यां कर्तृभिः चतुर्थी विभक्तिः कर्त्रे कर्तृभ्यां कर्तृभ्यः कर्त्रे कर्तृभ्यां कर्तृभ्यः पंचमी विभक्तिः कर्तुः कर्तृभ्यां कर्तृभ्यः कर्तुः कर्तृभ्यां कर्तृभ्यः षष्ठी विभक्तिः कर्तुः कर्त्रोः कर्तॄणां कर्तुः कर्त्रोः कर्तॄणां सप्तमी विभक्तिः कर्तरि कर्त्रोः कर्तृषु कर्तरि कर्त्रोः कर्तृषु अत्र द्वितीया विभक्त्यां बहुवचनं तदनन्तरं षष्ठी विभक्त्यां बहुवचनं
तत्र ऋकारस्य दीर्घमस्ति तत् सम्यक् लेखनीयं वक्तव्यं च कर्तॄन् कर्तॄणाम् एवम् अवगतम् इदानीं वाक्यानि रचयामः वा गायत्री महोदय प्रथमवाक्यम् अहं वदामि वा महोदय कार्यक्रमे तस्य कर्ता आगच्छति कार्यक्रमे तस्य कर्ता यः कर्ता भवति द डूयर सः कर्ता आगच्छति we can say कर्ता पित्रा सह कार्यालयात् आगच्छति अथवा कार्यालयं कर्ता पित्रा सह एवं कार्यालयम् आगच्छति अस्तु सम्यक् कर्तारं कार्य इदानीं गायत्री महोदये I can't understand, ma'am. Mहोदय न एकम् अस्ति the way you use balakah same way same you have to use same system there is no change only rikaranta pullinga shabdah that's all one more sentence पिता कर्तारं कार्यं कर्तारं पृच्छति पिता बालकः कर्तारं पृच्छति okay what's the meaning actually karta means a doer means a one who is working on it okay the one who does he is a karta in our karyam na sambhavati कर्तृभिः विना कार्यं न संभवति कर्तुं विना अथवा कर्तॄन् विना कार्यं न संभवति anybody who is working कार्यकर्ता Mahodaye, I shall try. Otherwise if you don't want to use this kartru shabda you can use other rikaranta shabdas like bhratru jamatru then duhitru dhatru pita pitru there is a trich pratyaya there that's why it becomes karta data evam datru vaktru sarvam asti kila Sundari Mahoday, I shall try. No, we'll go one by one. Okay. Kartik Mahoday, Bhavan eva vadatu. Gayatri Mahodaye, she will train at the end. Okay. Kartrun vina karyam na sambhavati astu. Kartrum प्रथमा विभक्त्यां करणीयं प्रथमा विभक्त्यां कार्यक्रमे कर्तारः आगमिष्यन्ति हरप्रसाद महोदय can I try वदतु देवम् एव दातृ धातृ धाता देवम् एव दाता दाता प्रथमतः प्रथमा विभक्तेः किं भविष्यति धातृ देवम् एव दाता देवः एव दाता देवः एव दाता देवः एव दाता
जनको एव दातारौ जनकाः एव दातारः हरप्रसाद महोदय भवान् वदतु। कार्यकर्ताः किम् आगच्छति? कार्यकर्ता कर्ताः आगच्छति किम्? Is it a visarga there? कर्ता न। No. Okay. कार्यकर्ता किम् आगच्छति? कदा आगच्छति? किं न Okay. कदा आगच्छति? Okay. कदा आगच्छति? तस्य प्रश्नः कार्यकर्ता आगच्छति वा इति। आगच्छति किम्? एवं वा? अस्तु अस्तु। Okay. आगच्छति वा अथवा आगच्छति किम्? अग्रे। हर्षा महोदय। हे कर्तः। एकनिमिषं हर्षा महोदय, तत्र महोदयः द्विवचने बहुवचने अपि वक्तुम् इच्छति। कार्यकर्तारौ प्रातःकाले आगच्छत and कार्यकर्तारः सायंकाले आगच्छन्ति। सम्यक्, बहु सम्यक् उक्तवान्। अग्रे हर्षा महोदय। हे कर्तः अत्र आगच्छतु। हे कर्तारो कृपया अत्र आगच्छतः। हे कर्तारः कृपया अत्र आगच्छन्तु। अग्रे हीना महोदय वा? पिता कर्तारं पृच्छति। पिता कर्तारौ प्रश्नं पृच्छतः। नो पिता पृच्छति एव। पितरौ कर्तारौ प्रश्नं पृच्छतः। पितरः कर्तारः प्रश्नान् पृच्छन्ति। सम्यक्, बहु सम्यक्। कर्तॄन् पृच्छन्ति। कर्तॄन् पृच्छन्ति। Sorry. So it will be कर्तॄन् means it is a dirgha, no? दीर्घमस्ति। ऋकारान्त दीर्घ। ऋकारान्त दीर्घ। Okay. अग्रे कार्तिक महोदय, भवान् उक्तवान् किल? महोदय, कर्तॄन् महोदय एकः प्रश्नः अस्ति। कर्तॄन् वा कर्तॄन् वा? कर्तॄन् एवं। नास्ति न? ऋकारस्य दीर्घमस्ति। धन्यवादः। अग्रे प्रिया महोदय। आं महोदय। बालकः कर्त्रा सह कार्यालयं गच्छति। जनकौ कर्तृभ्यां सह कार्यालयं गच्छतः। जनाः कर्तृभिः सह मन्दिरं गच्छन्ति।
अग्रे ऋता महोदये। जनकः कर्त्रे करवस्त्रं ददाति। तौ कर्तृभ्यां मोदकं ददतु। ददतु नास्ति, दत्तां। तौ उपयोगं कृतवती किल, तदर्थं दत्ताम्। अहं कर्तृभ्यः उपहाराणि ददामि। उपहारान् ददामि। अग्रे सुन्दरी महोदये। बालकः गृहकार्यस्य कर्ता। बालकः गृहकार्यस्य कर्ता। पंचमी विभक्त्यां वक्तव्यम्। प्रथमा विभक्ति उक्तवती। कर्तुः। पंचमी बालकात् एवमेव अत्र ऋकारान्तरूपमस्ति। यत्किमपि स्वीकरोतु महोदय, बालकात् अथवा कर्तु यत्किमपि स्वीकरोतु। महोदये, can I try? न इदानीं समयः अपि नास्ति, अतः अस्तु। अग्रे निर्मल महोदय, भवान् पंचमी विभक्त्याम्। ओके, पंचमी। अहं कर्तुः भीतः अस्मि। सदा भीतः एव अस्ति, किमर्थम्? What did he say? अहं कर्तुः अस्मि। भीतः afraid. भीतः अस्ति सः। कर्तुः भीतः अस्ति। कर्तभ्यां धनं स्वीकरोमि। अहं कृतभ्यः वरं स्वीकरोमि। अग्रे रमेश महोदय। कर्तृः रामस्य। आज ही बाद में करेंगे, तुम तुम्हारा बर्तन कर लो ना। हीना महोदय म्यूट करोतु। कर्तृः रामस्य अनुजः। कर्त्रोः रामस्य अनुजः रामः। कर्तृः अनुजः रामः। कर्त्रोः अनुजः रामः। कर्तॄणाम् अनुजः रामः। गायत्री महोदय, सप्तमी विभक्त्यां वदतु। I will try, Mahodaya. सगुणाः कर्तरि अस्ति। सन्ति। सगुणाः कर्तरि सगुणाः कर्तरि सन्ति। सगुणाः न सुगुणाः। सगुणासु सुगुण सुगुण कर्त्र्योः सन्ति। सगुणाः कर्तृषु
कर्तृषु सन्ति तत्र सुगुणाः इति वक्तव्यं तत् सम्यक् अस्तु इदानीं समयः अभवत् समापयामः अग्रिमकक्ष्यायां पुनः अभ्यासं कुर्मः ऋकारान्तशब्दानां महोदय अग्रिमकक्षायां सार्ध अर्धघटिकां अग्रिमे कर्तुं शक्यते वा किञ्चित् न महोदय अत्र मम क्लेशः भविष्यति क्लेशः भविष्यति वा 4:45 न भविष्यति वा पतिः सार्धषड्वादने भोजनं कृत्वा कार्यालयं गच्छति कार्यमस्ति पाककार्यमस्ति अतः भवती उत्तमा भवती आगतवती इति एव she is starting at 4:15 in the morning. It's 4:15 for her in the morning right now. So I get up at 3 o'clock. So yeah, so do you get up every day at 3 o'clock? Oh. Waking up at 3 o'clock is okay, but teaching at 4:15 is something. That I have been doing since long, so it's not a problem. Wonderful. So I am also learning along with you all so many things. I to enjoy Where are you now, Mahodaya? Kuwait. Right now I am in Kuwait. Okay. So I owe so much of appreciation for you. Really? I too have appreciation for everybody, all of you. No, this 3 o'clock I admire really. Nice to have you. अस्तु समापयामः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 हरिः ॐ अस्तु अग्रिमकक्ष्यायां मिलामः धन्यवादः महोदय धन्यवादः